Namo
वर्तिने छव्यप्तगेशाय नमः सहस्राक्षाय शतधन्वने च नमो गिरिशाय दिविष्टाय च नमो एरुष्टमाद शेषुमदे च नमो हरस्ताय च वामनाय च नमो बृहदे च वरिषीदते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च विराज च नमः शीघ्रियाय च शीघ्राय च नमो गूर्ण्याय च वस्वन्याय च नमः श्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च कल्याय च नमः श्रोत्याय च नान्याय च नमो वन्याय च कस्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आदितेनाय याशुरधाय च नमः शूराय च वविन्दते च नमो ఒకటే వీడియో వస్తాయా नमो बिल्बिने च वचने च नमः श्रुताय च श्रुतसेनाय च ओम नमो नमो दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृद्धाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च शुधिमते च नमस्तीक्ष्णेशवे च जिधिने च नमस्ताजुताय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमस्कार्त्याय च नीत्याय च नमः पञ्च्याय च सरस्याय स्वामी वारिके पंचामृत